त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि
प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम्
शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणौ त्वदन्यपाणिभ्याम्
अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव चरणावेव निपुणौ त्वदन्यपाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनय
भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणम् त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणम् त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणम् त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणम् त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणम् त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणम् त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणम् त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणम् त्वदन्यक्पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभिद्यविनया भयात्रातुं तातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव कि चरणावेव निपुणम्